बालार्कप्रभमिन्द्रनीलजठिलम् भस्माङ्गरागोज्ज्वलम् शान्तम् नादविलीनचित्तपवनम् शार्दूलचर्माम्बरम् ब्रह्मज्ञैः सनकादिभिः परिवृतम् सिद्धैः समाराधितम् आत्रेयम् समुपास्महे हृदि मुदा ध्येयम् सदा योगिभिः दिगम्बरम् भस्म विलेपिताङ्गम् चक्रम् त्रिशूलम् डमरुम् गदाम् च पद्मासनस्थम् शशिसूर्यनेत्रम् दत्तात्रेयम् ध्येयमभीष्टसिद्धये ॐ नमो श्रीगुरुम् दत्तम् दत्तदेवम् जगद्गुरुम् निष्कलम् निर्गुणम् वन्दे दत्तात्रेयम् नमाम्यहम् ब्रह्मालोकेश भूतेश शङ्खचक्रगदाधरम् पाणिपात्रधरम् देवम् दत्तात्रेयम् नमाम्यहम् सुरेशवन्दितम् देवम् त्रैलोक्यलोकवन्दितम् हरिहरात्मकम् देवम् दत्तात्रेयम् नमाम्यहम् निर्मलम् नीलवर्णम् च सुन्दरम् श्यामशोभितम् सुलोचनम् विशालाक्षम् दत्तात्रेयम् नमाम्यहम् त्रिशूलम् डमरुम् मालाम् जटामुकुटमण्डितम् मण्डितम् कुण्डलम् कर्णे दत्तात्रेयम् नमाम्यहम् विभूतिम् भूषितम् देहम् हारकेयूरशोभितम् अनन्तप्रणवाकारम् श्रीदत्तात्रेयम् नमाम्यहम् प्रसन्नवदनम् देवम् भुक्तिमुक्तिप्रदायकम् जनार्दनम् जगत्राणम् दत्तात्रेयम् नमाम्यहम् राजराजम् मिताचारम् कार्तवीर्यवरप्रदम् सुभद्रम् भद्रकल्याणम् दत्तात्रेयम् नमाम्यहम् अनसूया प्रियकरम् अत्रिपुत्रम् सुरेश्वरम् विख्यातयोगिनाम् मोक्षम् दत्तात्रेयम् नमाम्यहम् दिगम्बरतनुम् श्रेष्ठम् ब्रह्मचर्यव्रते स्थितम् हंसम् हंसात्मकम् नित्यम् दत्तात्रेयम् नमाम्यहम् कदा योगी कदा भोगी बाललीला विनोदग्रह दशनैरत्नसङ्काशैः दत्तात्रेयम् नमाम्यहम् भूतवाता भवत्रासः ग्रहपीडा तथैव च दरिद्रव्यसनध्वंसी दत्तात्रेयम् नमाम्यहम् चतुर्दश्याम्बुधे वारे जन्ममार्गशिरे शुभे तारकम् विपुलम् वन्दे दत्तात्रेयम् नमाम्यहम्
रक्तोत्पलदलम् पादम् सर्वतीर्थसमुद्भवम् वन्दितम् योगिभिः सर्वैः दत्तात्रेयम् नमाम्यहम्। ज्ञानदाता प्रभुः साक्षात् गतिर्मोक्षप्रदायिने आत्मभूरीश्वर कृष्णः दत्तात्रेयम् नमाम्यहम्। भृगुविरचितमिदम् दत्तात्रेय पारायणान्वितम् साक्षाद्यद्वत् स्वयम् ब्रह्म दत्तात्रेयम् नमाम्यहम्। प्राणिनाम् सर्वजन्तूनाम् कर्मपाशप्रभञ्जनम् दत्तात्रेयस्तुतिस्तोत्रम् सर्वान् कामानवाप्नुयात्। अपुत्रो लभते पुत्रम् धनधान्यसमन्वितः राजमान्यो भवेत् लक्ष्मी अप्राप्यम् प्राप्नुयात् नरः। त्रिसन्ध्यम् जपमानस्तु दत्तात्रेयस्तुतिम् सदा तस्य रोगभयम् नास्ति दीर्घायुर्विजये भवेत्। कूष्माण्डडाकिनी पक्ष पिशाच ब्रह्म राक्षसाः स्तोत्रस्य श्रुतमात्रेण गच्छन्त्यत्र न संशयः। एतद्विशति श्लोकानाम् आवृत्तिम् कुरु 20 तस्यावृत्तिसहस्रेण दर्शनम् नात्र संशयः।